संशया चितोज्ञानं स्वरूपाणां ज्ञानकोटिविचक्रिया यदित्वरूपिणि विशिष्टमनन्वतस्थिते दुर्गवर्गे संहारे सर्वभूतात्मवर्धिनि निर्ममे निर्मले नित्यनित्यनन्दपदेशिने शिवभयानि रुद्राणि जीवात्मपरिशोधिने अम्बाम्बिकमानं पाहि मां शिवे दृश्यन्त विषयाकारग्रहणे स्मरणे छदि प्रदा विश्वय ददाते वां साक्षतां गणनस्यते जाग्रतं ये सदस्यं भदेनेश्वरमः सदां भादयस्तों राज्यत्रिपादीनने परः भूतनामात्मसंवृद्धा दुर्गात्मदेवता प्रबन्धेदं सद्फलं यदापतिः यथाशरमिदं पुण्यं प्रातर्दयमानवावणे धनात्मकः सर्वात्मया सर्वमाङ्गल्ये सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्येन्द्रियं देवीं नारायणि नमोऽस्तुते मधुकैटपवित्रापविभ्रादिं वरदे नमः रूपं देहि जयं देहि यशो देह्यं जयं देहि मयूरासुरसंहारविदात्रिं वरदे नमो रूपं देहि भूमवेत्रादिं वरदे भूमदेहि चण्डमुण्डप्रबन्धनविदात्रे वरदरूपं देहि अचिन्तचरितें चिन्तनाशे रूपं देहि पुत्रान् देहि धनं देहि धान्यं देहि नमो देह मे रूपं देहि जयं देहि यशो देहि आरोग्यं देहि ऐश्वर्यं देहि आरोग्यं देहि ऐश्वर्यं देहि नमो भगवते धातु महास्तोत्रं वरेन्द्रः सद्वस्त्रं वाप्नोति सर्वदा ॐ हे देवी सदा परारक्ष अपराधस्तोत्रम् ॐ नमः చివరి లైన్లో టెంట్ వేసి